श्री सद्गुरु श्रीसच्चिरा श्रीगणेशाय नमः श्रीगणेशपञ्चरत्नस्तोत्रं मुदाकरातमोदकं सदा विमुक्तिसाधकं करादरावतं सकं विलासिलोकरक्षकम् नायकैकनायकं विनाशिते बदैत्यकं नतासुभासुनाशकं नमामितं विनायकं नतेतरातिभीकरं नवोदितार्कभास्वरं नमः सुरारिनिर्जनं नतादिकापदुद्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकसङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भक्तमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं नमस्करं नमस्कृतां नमस्करोमिस्वरम् अकिञ्चनातिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वनम् पञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुरा नवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्त हीनमन्तराय कृन्तनं रुदन्तरे निरन्तरं वसन्तमेव योगिना त्वमेकदन्तमेव विचिन्तयामि सन्ततम् पञ्चरत्नमादरेण योऽन्वहं प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम् अरोगता मदोसतां सुसाहितीं सुपुत्रतां समाहिता युरष्टभूतिमव्युपैति सोचिरात्